व्याख्या मुद्रां करसरसिजै पुस्तकं शङ्खचक्रे बिभ्रद्भिन्नस्फटिकरुचिरे पुण्डरीके निषण्णः अम्लानश्रीरमृतविशदैरंशभिः प्लावयन्माम् आविर्भूयादनघमहिमा मानसे वागधीशः। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। संस्कृतशौर्यम् इति आमुखपटले सम्बद्धाः समेऽपि विद्वांसः समेऽपि जिज्ञासवः छात्राः सहृदयाः सज्जनाः एतस्य संस्कृतशौर्यम् इति आमुखपटलस्य संस्थापकः प्रबन्धकश्च डॉक्टर राजकुमारः समेषां स्वागतं वर्तते तस्मिन् महाभाष्यव्याख्याने। मान्याः, साम्प्रतं महाभाष्यस्य चतुर्थाध्यायस्य द्वितीयपादस्य व्याख्यानं प्रचलति। अद्य ऋतूक्तादिसूत्रान्ताठक अनुब्राह्मणादीनि वसंतादिभ्यष्टक सूत्राच्चकोपधात् छंदो ब्राह्मणानि च तद्विषयाणि प्रोक्ताल्लुक एतेषां सूत्राणां यथासमयम् अत्र व्याख्यानं भवति। ऋतूक्तादिसूत्रान्ताठक इति सूत्रस्य काशिकादृष्ट्या विचारः पूर्वदिने सञ्जातः। अद्य भाष्यदृष्ट्या विचारः एतस्य क्रियते। भाष्यकारः कथयति उक्थादित्युच्यते कानि पुनः उक्थानि, अर्थात क्रतुक्थादिसूत्रान्ताठक इति सूत्रे कृतशब्दः पृथक्तया पठितः। उक्थादि इति गणपाठत्वेन अत्र कृतः वर्तते। सूत्रान्तात् इत्युक्ते सूत्रान्तः प्रातिपदिकविशेषः एवं रूपेण एतेषां समेषां तत्र ग्रहणं कृतं वर्तते। तत्र प्रश्नः उदेति उक्थादि यदुच्यते कानि पुनः उक्थानि, अर्थात् उक्तपदेन कस्य ग्रहणं भवति, के च तत्र उक्थादिगणे पठिताः वर्तन्ते इति विषये भाष्यकारस्य तत्र प्रश्नः भवति। भाष्यकारः कथयति उक्थादि इत्युक्ते उक्थ इति सामगानविशेषः, सामादि उक्थ इत्युच्यते। यद्येवं सामगमात्रे औक्थिकः इति प्राप्नोति चेत् उक्थानि सामानि इत्युच्यते, तर्हि सामगानमात्रे औक्थिकः इति प्रयोगः स्यात्। सर्वे औक्थिकाः स्युः, सर्वे गानविशेषाः मन्त्राः। उच्यते नैष दोषः, अत्र दोषः नास्ति, तादर्थात् ताच्छाप्यं भविष्यति। अर्थात् अन्ये साममन्त्राः अपि उक्ताद्यर्थत्वात् तत्र उक्तानि वक्तुं शक्यन्ते। एवं रूपेण तेषां तथा ग्रहणम् उच्यते। उक्तार्थम् उक्तम् उक्तम् एवं रूपेण अत्र भाष्यकारः तादर्थात् ताच्छाप्यं भविष्यति। उक्तार्थम् उक्तम्, ये उक्तानि अधीते औक्थिकः, यज्ञमधीते याज्ञिकः। अत्र कृतु इत्युक्ते कृत्वर्थकाः शब्दाः सर्वे गृह्यन्ते, अतएव यज्ञ शब्दः अत्र गृहीतः भवति। यज्ञमधीते याज्ञिकः इति भवति। य इदानीम् औक्थिक्यं याज्ञिक्यं चाधीते कथं तत्र भवितव्यम्? यः एवं भूतः कश्चन यः औक्थिक्यं, तत्र औक्थिकस्य भावः औक्थिक्यं, याज्ञिकस्य भावः याज्ञिक्यम्। अत्र कथम् अत्र स्यात्? तदा उच्यते तत्र औक्थिकः याज्ञिकः इत्येव भवितव्यम्। अर्थात् औक्थिकं चाधीते याज्ञिकं चाधीते इत्येव कथनीयम्। औक्थिक्यं याज्ञिक्यम् अधीयते इति वक्तव्यम्। कथम् अत्र प्रश्नः भवति, कथं तत्र औक्थिक्यम् इति न भवितव्यं, याज्ञिक्यम् इति न भवितव्यम्, औक्थिकः याज्ञिकः इत्येव भवितव्यम्। तदत्र विचारः भवति।
एकदेशरीत्या अत्र पूर्वं वार्तिककारः वदति तस्येदं प्रत्यया लुक् तस्येदं प्रत्यया लुग् वक्तव्यः तस्येदं प्रत्ययस्य च अत्र तस्येदम् इति सूत्रेण विहितः यः प्रत्ययः तस्य अत्र तस्येदम् इति प्रत्ययात् अत्र लुग् वक्तव्यः तस्येदं प्रत्ययस्य लुग् भवति प्रश्नः भवति तस्य तर्हि वक्तव्यो वा उच्यते न वक्तव्यः तर्हि कथं तस्य सिद्धिः स्यात् भाष्यकारः अत्र समादधाति इह अस्माभिः त्रैशब्दं साध्यम् अर्थात् अस्माभिः अत्र त्रयः शब्दाः साध्याः वर्तन्ते तत्र के शब्दाः सन्ति उक्तानि अधीते औत्थिक्यम् अधीते औत्थिकः अर्थात उक्तानि अधीते इति वदतु औत्थिक्यम् अधीते इति वा वदतु अत्र प्रयोगः औत्थिकः इत्येव भवति तत्र द्वयोः शब्दयोः समानार्थयोः एकेन विग्रहः द्वयोः शब्दयोः समानार्थयोः नाम उक्तानि अधीते औत्थिक्यम् अधीते अत्र स्वार्थे शय प्रत्ययः उक्त एव उक्तकः तस्य अभावः औत्थिक्यम् एवं रूपेण अत्र वर्तते तत्र द्वयोः शब्दयोः समानार्थयोः उक्त औत्थिक्य इत्यनयोः एकेन उक्तम् अधीते इति रूपेण अत्र विग्रहः अपरस्मात् उत्पत्तिः भविष्यति अपरस्मात् अर्थात् अत्र उक्त शब्दात् अत्र ठक् प्रत्ययः स्यात् तेन औत्थिकः इति रूपं भवति अपरस्मात् उत्पत्तिर्भविष्यति अविरविक न्यायेन इत्यस्य तात्पर्यं भवति यथा एकः अवि गच्छति तदेव तत्र द्वितीयम् अपि अविः गच्छति एवं रूपेण अत्र अविक न्यायः अत्र वर्तते तेन रूपेण कस्माचित् इत्यत्र भवति तद् यथा अवैरमांसम् इति विगृह्य अविक शब्दात् उत्पत्तिर्भवति आविकम् इति यथा अवेह मांसम् इति विगृह्य अविक शब्दात् उत्पत्तिर्भवति तेन आविकम् इति भवति एवं उक्तानि अधीते इति विगृह्य औत्थिक इति भविष्यति औत्थिक्यम् इति विगृह्य वाक्यमेव औत्थिक्यम् इति विग्रह वाक्ये भवति एतद् विषये अत्र कैयटः किञ्चित् समादधाति उक्तशब्दः येषु सामसु रूढः तानि अधीयानः प्रत्ययः नेष्यते उक्तशब्दः येषु सामसु रूढः तानि अधीयाने अत्र प्रत्ययः न भवति यत् अधीयाने प्रत्ययिष्यते तत्र उक्तशब्दः रूढः नास्ति उक्तार्थमिति इति निर्देशमादाय कथयति सामलक्षणं प्रातिशाख्यं शास्त्रम् सामलक्षणम् अर्थात् सामबोधकं यत् प्रातिशाख्यं शास्त्रं वर्तते तत् उक्त इत्युच्यते मुख्यार्थ अभिधायिनः उक्तशब्दात् प्रत्ययः नेष्यते तत्र वाक्यमेव भवति उक्तानि अधीते वेत्ति वा तत्र वेद वा तर्हि उक्तशब्देन गौण्यावृत्त्या सामलक्षणम् औत्थिक्यम् उच्यते अत्र य इदानीं तत्र यद् भाष्यग्रन्थः यः वर्तते तत्र यत् लिखितं वर्तते तत्र य इदानीम् औत्थिक्यं याज्ञिक्यं चाधीते तत्र कथं भवितुम् इति प्रतीकमादाय भाष्यकारः कथयति औत्थिकानाम् आम्नायः इति इदम् अर्थे छन्दोगः औत्थिकः तो छन्दोगौत्थिक इति सूत्रेण अत्र ञः प्रत्ययः भवति तेन अत्र औत्थिक्य इति शब्दः भवति तस्येदं प्रत्ययादिति इति विषये वदति अध्येत्रि वेदित्रि
अनयोः उत्पन्नस्य माणः उत्पन्नस्य अणः लुक् भवति अत्र अद्रेति वेदित्रि इत्यनयोः उत्पन्नस्य अणः अत्र लुक् भवति आम्नाय विहितस्य ञस्य च आम्नाय विहितस्य यस्य च लुक् भवति एवं रूपेण अत्र कैयटः एतस्य व्याख्यानं विदधाति। अग्रे तावत् श्लोकवार्तिकं वर्तते। विद्या लक्षण कल्प सूत्रांतादकल्पादे ऋक् स्मृतः। विद्या लक्षण कल्प सूत्रांतात् अकल्पादे अत्र इकक् प्रत्ययः भवति। यथा वायस विद्या सर्प विद्या गोलक्षण अश्वलक्षण पराशर कल्प वार्तिक सूत्र संग्रह सूत्र। तो एवं वायस विद्याम अधीते वेत्ति सर्व विद्याम अधीते वेत्ति गोलक्षणम अधीते वेत्ति अश्वलक्षणम अधीते वेत्ति पराशर कल्पम अधीते वेत्ति एवं पर कल्पम अधीते वेत्ति वार्तिक सूत्रम अधीते वेत्ति संग्रह सूत्रम अधीते वेत्ति। अत्र सर्वत्र अनेन वार्तिकेन अत्र इकक् प्रत्यय कृते सति वायस विद्यिकः सार्व विद्यिकः गोलक्षणिकः अश्वलक्षणिकः पाराशर कल्पिकः पारकल्पिकः वार्तिक सूत्रिकः संग्रह सूत्रिकः एवं रूपेण एते प्रयोगाः सिद्ध्यन्ते। प्रश्नः भवति अकल्पादिरिति किमर्थम्? अत्र कल्पादिः न भवेत्। यथा अत्र कल्पसूत्रम् तो कल्पसूत्रम् अधीते काल्पसूत्रः अत्र तदिति तद्वेदि सूत्रेण अण् प्रत्ययः भवति। विद्या च नङ्ग क्षत्र धर्म त्रिपूर्वा। तो विद्या च नङ्ग क्षत्र धर्म त्रिपूर्वेति वक्तव्यम्। अर्थात् अत्र यस्मिन् शब्दे तत्र अत्र विद्या इति शब्दः एवं अत्र एवं रूपेण विद्या एवमेव तत्र क्षत्र धर्म त्रि पूर्वाः शब्दाः सन्ति। एवं तत्र विद्याचानङ्ग इति लिखितं वर्तते। विद्याचानङ्ग इति सूत्रस्य इति तात्पर्यस्य किं वर्तते? अत्र विद्या अचानङ्ग क्षत्र विद्या च अनङ्ग अर्थात् अंगभूता विद्या स न भवेत्। तत्र भिन्ना विद्या तो विद्या च अनंग अंग विद्या क्षत्र विद्या धर्म विद्या त्रिविद्या एते शब्दाः वर्तन्ते। तो अंग विद्याम अधीते क्षत्र विद्याम अधीते धर्म विद्याम अधीते त्रिविद्याम अधीते इत्यनियात् अत्र सर्वेभ्यः शब्देभ्यः अत्र अण् प्रत्यय कृते सति आंग विद्या क्षात्र विद्या धर्म विद्या त्रैविद्या इति रूपं भवति। त्रैविद्या इत्यस्य किं तात्पर्यम्? एतस्य विषये प्रदीपकारः भवति त्रया अवयवा विद्या त्रिविद्या ताम अधीते त्रैविद्या अथवा तिस्रः विद्या अधीते इति क्रियमाणे अत्र द्विगोर् लुक् इति लुक् स्यात् तेन त्रैविद्यः इति रूपं तिस्रः विद्याः अधीते इति न स्यात् अपितु त्र्यवयवा विद्या त्रयः अवयवाः यस्या सा त्रवयवा त्रिविद्या चासु विद्या त्रिविद्या एवं रूपेण त्रिविद्याम अधीते इति त्रैविद्यः इति भवति। आख्यानाख्यायिके इतिहास पुराणेभ्यः ठग वक्तव्यः। आख्यानवाचकः यः शब्दः आख्यायिकावाचकः यः शब्दः इतिहासवाचकः पुराणवाचकः इति शब्दाः सन्ति तेभ्यः अत्र ठक् प्रत्ययः भवति। यथा यवक्रीतिम् आख्यानम् अधीते इति यावक्रीतिकः प्रियंगुख्यान प्रियंगु आख्यानम् अधीते इति प्रयंगविकः
एवमेव तत्र ययाति ययात्याख्यानमधीते इति यायातिकः एवं वासवदत्ताम् आख्यायिकाम् अधीते इति वासवदत्तिकः सुमनोत्तराम् आख्यायिकाम् अधीते सौमनोत्तरिकः एवं इतिहासं विधीते ऐतिहासिक पुराणम् अधीते पौराणिक एवं एते शब्दाः सिद्धन्ते। अत्र एतस्मिन् विषये अत्र आख्यानाख्यायिकेतिहास पुराणेभ्यः वक्तव्यः इति विषये कैयटः कथयति। अत्र आख्यान शब्देन आख्यायिका शब्देन शब्दस्य ग्रहणं न भवति अपितु अर्थस्य ग्रहणं भवति। अर्थात् आख्यानवाचकाः ये शब्दाः आख्यायिकावाचकाः ये शब्दाः ते गृह्यन्ते, किन्तु इतिहास इत्यनेन इतिहास शब्दस्य ग्रहणं पुराण इत्यनेन पुराण शब्दस्य ग्रहणं तो द्वयोः अर्थग्रहणं द्वयोः स्वरूपग्रहणम् इति कथयति। यथा यावक्रीतिकः इति विषये कथयति यावक्रीताधिकारेण कृतम् आख्यानम् उपचारात् यावक्रीत शब्देन तत् आख्यानमुच्यते तदधीते वेदवा यावक्रीतिकः एवमेव प्रियंगाधिकारकृत आख्यानाध्यायी प्रयंगविकः वासवदत्तिके वासवदत्ताम् अधिकृत्य कृता आख्यायिका वासवदत्तिका अत्र तस्य कृते अधिकृत्य कृते ग्रन्थे इति सूत्रेण वृद्धार्थे 6 प्रत्ययः प्राप्तः आसीत् तत्प्रवाद्य अनेन अत्र ठक् प्रत्ययः भवति एवमेव सर्वत्र भवति। अग्रे तावत् वार्तिकं भवति सर्वसादेर्द्विगोश्च लः वक्तव्यः। अर्थात् अत्र सर्वशब्दः यस्मात् आदिः भवति स शब्दः यस्मात् आदिर्भवति एवं भूतः यः शब्दः एवञ्च द्विगुसमास समस्त शब्दः यथा सर्वे च ते वेदाः इति सर्ववेदाः सर्वे च ते तन्त्राः इति सर्वतन्त्राः। अत्र सर्वतन्त्रात् सर्ववेद शब्दात् अत्र किं भवति अत्र लो प्रत्ययः भवति तेन ल इत्यत्र अकारः शिष्यते तेन सर्ववेदः सर्वतन्त्रः एवमेव तत्र सवार्तिकम् अधीते वार्तिकेन सह वर्तते सवार्तिकः ग्रन्थः सवार्तिकं ग्रन्थमधीते सवार्तिकः इदं संग्रहेण सह वर्तते ससंग्रहः ससंग्रहं ग्रन्थम् अधीते इति ससंग्रहः। एवं पंचकल्पाः पंचानां कल्पानां समाहारः इति पंचकल्पाः द्वयोः तन्त्रयोः समाहारः द्वितन्त्रः। अत्र तो पंचकल्पं द्वितन्त्रम् एवं अत्र अथवा पंचकल्पान् अधीते वेत्ति द्वौ तन्त्रौ अधीते वेत्ति द्वौ वेदौ अधीते वेत्ति एवं रूपेण अत्र समासे सति अथ च अत्र अनेन सूत्रेण वार्तिकेन लः प्रत्यये कृते सति सवार्तिकः ससंग्रहः पंचकल्पः द्वितन्त्रः द्विवेदः एते प्रयोगाः भवन्ति। अनुसूरलक्ष्यलक्षणे सर्वसारे दिगोशलः इकन पदोत्तर पदात् तत्षष्ठे शिकन पथः इति श्लो अत्र संग्रहवार्तिकम् अत्र वर्तते। समेषाम् अत्र संग्रह कृता वर्तते यत्र अनुसूरलक्ष्यलक्षणे अनुसूरलक्ष्यलक्षणे इति कृत्वा अत्र अनुसु शब्द लक्ष्य शब्द लक्षण शब्द सर्वादि शब्द सादि शब्द द्विगु शब्द एवं अत्र पदोत्तर पद शब्दः वर्तते तस्य इकन प्रत्ययः क्वचित् शिकन प्रत्ययः भवति एवं रूपेण अत्र कृतः वर्तते। एतद् विषये कैयटः कथयति अनुसु शब्दः ग्रन्थविशेषवाची वर्तते तस्मात् ठक् प्रत्ययः भवति एवं लक्ष्यलक्षण शब्दः अनुसूम अधीते इति ठक् प्रत्ययः भवति। अनन्तरं विशुसात्मेति क देशे कृते सति
केणः इति ह्रस्वे च कृते सति आनुसुकः इति रूपं भवति। एवं लक्ष्यम् अधीते लाक्षिकः, लक्षणम् अधीते लाक्षणिकः। अत्र पूर्वमधीते इति विषये अत्र इकन् प्रत्यय अत्र पूर्वपदिकः, पूर्वपदम् अधीते पूर्वपदिकः इति भवति। एवमेव अत्र शतपथम् अधीते शतपथिकः, शतपथी अत्र शिकन् प्रत्ययः शतषष्ठे एवं षष्टिपथिक शब्द अर्थात शतपूर्वक पथिन शब्दः, षष्टिपूर्वक पथिन शब्दः। तो शतपथम् अधीते शतपथिकः शतपथिकी एवं षष्टिपथम् अधीते षष्टिपथिकः षष्टिपथिकी एवं रूपेण एतस्य व्याख्यानं सञ्जातम्। अधुना तावत् अनुब्राह्मणादिनिः इति सूत्रं वर्तते। एतस्य सूत्रस्य विषये अत्र व्याख्यानं कुर्वन् काशिकाकारः वदति यत् अनुब्राह्मण शब्दात् इनिः प्रत्ययः भवति तदधीते तद्वेद इत्यस्मिन् विषये। एतत् सूत्रम् अणप्रत्ययस्य अपवादः वर्तते। तेन ब्राह्मण सदृशः एवं ग्रन्थः अनुब्राह्मणम्, ब्राह्मण सदृशः ग्रन्थः अनुब्राह्मणं भवति। अनुब्राह्मणम् अधीते अनुब्राह्मणी, अनुब्राह्मणिनौ, अनुब्राह्मणिना अत्र इनि प्रत्ययः भवति। अत्र अधीते वेत्ति इति अर्थे इनि प्रत्ययः, मत्वर्थे अतिनिषणो इति सूत्रेण तत्र इनि प्रत्ययः भवति। तत्र प्रश्नः भवति अत्र अतिनिषणो इति इनिना सिद्धं, तत्र तस्मात् ठन्नपि प्राप्नोति, तो अनभिधानात् न भविष्यति, अणः निवृत्त्यर्थं तर्हि एतद् वचनं वर्तते। एवं रूपेण एतस्य व्याख्यान विषये अत्र काशिकाकारः व्याख्यातवान्। भाष्यकारः कथयति अयं योगः शक्यः अवक्तुं। कथम अनुब्राह्मणेनो अनुब्राह्मणः इति इनिना एतन् मत्वर्थीयेन सिद्धम्। अत्र अध्येत्री वेदित्रोः अनभिधानात् अणन भविष्यत् तद्वादनार्थमपि एतत् सूत्रं न कर्तव्यम्। अत्र मतद्वयम् आगतम् यत् अनुब्राह्मणादिनिः इति सूत्रस्य आश्रयणं करणीयम् अनुब्राह्मणी, अनुब्राह्मणिनौ, अनुब्राह्मणः एतेषां शब्दानां साधुत्वाय। भाष्यकारः एतस्य प्रत्याख्यानं कुर्वन् कथयति यत् मत्वर्थ अत इनिषणौ इति सूत्रेण एव एतत् सिद्धिः भवितुम् अर्हति। एतद्विषये अतः एतत् सूत्रस्य आवश्यकता नास्ति, एतत् सूत्रस्य प्रत्याख्यानमेव वरं वर्तते इति रीत्या एतत् सूत्रस्य प्रत्याख्यानम् अत्र विदधाति भाष्यकारः। अत्र एतद् विषये काशिकाकारः वदति यत् अणप्रत्ययवाधनार्थम् एतस्य सूत्रस्य आवश्यकता वर्तते, किन्तु तस्यापि प्रत्याख्यानं कुर्वन् कथयति कैयटः यत् अणप्रत्ययवाधनार्थम् अपि एतस्य सूत्रस्य आवश्यकता नास्ति, यतोहि तत्र अनविधानात् अत्र अध्येत्री अर्थे वेदित्री अर्थे अत्र एतस्मात् शब्दात् अणप्रत्यय विधानस्य अत्र अणप्रत्ययस्य विधानं न भवितुमर्हति। कथम् अनविधानात्? अतः एतत् सूत्रं प्रत्याख्यातव्यमेव इति अनेन रूपेण एतत् सूत्र प्रत्याख्यानं भवति। किन्तु अत्र किं करणीयम्? यतोहि अत्र प्रत्याख्यान विषये भाष्यकारः वदति तस्य प्रत्याख्यानं वरम्। एवमेव अत्र कैयटोपि तथैव स्वीकरोति, किन्तु अनुब्राह्मणमधीते
इति विग्रहे अनुब्राह्मणी इति शब्दस्य सिद्धये एतस्य सूत्रस्य आवश्यकता वर्तते न वा इति विचारः करणीयः। यतो हि अत्र अनुब्राह्मणम् अधीते अनुब्राह्मणं वेद इत्यर्थे अनुब्राह्मणी शब्दः सिद्धः भवेत्। एतदर्थमेव अनुब्राह्मणादिनिः इति सूत्रं भगवता पाणिनिना विरचितं वर्तते। अनुब्राह्मणी अनुब्राह्मण अनुब्राह्मणिनः एते शब्दाः यथा कथञ्चित् सिद्धाः भवन्तु इति धिया अनुब्राह्मणादिनिः इति सूत्रस्य उपदेशः न कृतः पाणिनिना। अतः ज्ञायते यत् तदधीते तद्वेद इति सूत्रेण तदर्थे अत्र अण प्रत्यये सति अनुब्राह्मणः इति प्रयोगः स्यात्, अनुब्राह्मणी इति प्रयोगः न स्यात्। तदर्थे एतत् प्रयोग सिद्धये अनुब्राह्मणादिनिः इति सूत्रम् आवश्यकमेव। अनुब्राह्मणी इति सूत्रं यदा अतिन ठनौ इति सूत्रेण तत्र क्रियते तर्हि कदाचित् ठन प्रत्ययः अपि स्यात्, तेन अनुब्राह्मणिकः इति स्यात्, अनुब्राह्मणी भी इत्यपि स्यात्। किन्तु तत्र अनुब्राह्मणम् अस्ति अस्य इति विग्रहे कृते सति तत अनुब्राह्मण ग्रन्थः तेन अधीतो वा न वा अधीतो वा इति कथं स्यात्। अनुब्राह्मणम् इति ग्रन्थः अस्ति यस्य पार्श्वे यतस्य अध्ययनं न कृतवान् वर्तते तस्य कृतेपि अनुब्राह्मणी इति प्रयोगः भवितुमर्हेत्। किन्तु अत्र अनुब्राह्मणी इति प्रयोगः कस्य कृते भवेत्? यः अनुब्राह्मण ग्रन्थं जानाति अधीतेव तस्य कृते भवेत् इति कृत्वा तदर्थलाभाय अनुब्राह्मणादिनिः इति प्रयोगः तत्र सूत्रम् अत्र आवश्यकं वर्तते। तद् तत्र तात्पर्यमादायैव अत्र भगवता पाणिनिना एतत् सूत्रं विहितम्। अतः एतस्य सूत्रस्य प्रत्याख्यानं न भवति। अत्र एतद् भाष्यम् अत्र एकदेशी भाष्यम् इत्यपि वक्तुं शक्यते। अग्रे तावत् सूत्रं वर्तते वसन्तादिभ्यष्ठक्। वसन्तादिभ्यष्ठक् इति सूत्रविषये अत्र काशिकाकारः वदति यत् वसन्त इत्येवमादिभ्यः ठक् प्रत्ययः भवति तदधीते तद्वेद इत्यस्मिन् विषये एतत् सूत्रमपि अणप्रत्ययस्य अपवादः वसंत सहचरितः अयं ग्रंथः वसंतः। अर्थात यद्यपि वसंत इति शब्दः ऋतुवाची, अत्र वसंत इति शब्देन कस्यचित् ग्रन्थस्य ग्रहणं नास्ति, किन्तु वसंत सहचरितः अयं ग्रन्थः वसंत इति पदेन उच्यते। अतः तं वसंतम् अधीते वासन्तिकः एव वर्षा तत्र वर्ष इति शब्दः वर्तते। वर्षा इति शब्दः वक्तुं शक्यते। वर्षा सहचरितः अयं ग्रन्थः वर्षः, तो तं वर्षम् अधीते इति वार्षिकः। एवमेव अत्र एतस्मिन् गणपाठे वसंत वर्षा शरद हेमंत शिशिर प्रथम गुण चरम अनुगुण अपर्वन अथर्वन एते शब्दाः अत्र पठिताः सन्ति। भाष्यकारः अत्रापि उच्यते अयुक्तोऽयं निर्देशः अधीते वेदि इति न च वसन्तः नाम अध्ययनमस्ति। वसन्तः नाम अध्ययनं, वसन्तस्य किं रूपम् अध्ययनं स्यात्। अतः अयं वसन्तादिभ्यष्ठक् इति सूत्रमेव एतत् सूत्रं यद् वर्तते तत् अयुक्तः, तत्र तस्य निर्देशः अयम् अयुक्तः वर्तते। भाष्यकारः समादधाति एवं नैष दोषः। साहचर्यात् ताच्छाप्यं भविष्यति। यथा कश्चित् एवं भूतः जनः यः वसंत ऋतौ कमपि ग्रन्थं निर्मितवान्, कश्चन विद्वान्, तर्हि वसन्तेन सहचरितः सः ग्रन्थः वसन्त इत्युच्यते। अथवा वसंत ऋतुमादाय कश्चन काव्यग्रन्थः केनापि रचितः
तस्यापि न वसन्तः भवति। अतः वसन्त ऋतुं वसन्तर्तु साहचर्यात् सह ग्रन्थोऽपि वसन्तः भवति। अतएव तात् साहचर्यात् ताच्छाप्यं भविष्यति इति भाष्यकारः कथयति। अतः वसंत सहचरितम अध्ययनम तत्र वसन्तः अध्ययनं भवति। तादृशं वसन्तम् आदाय अत्र अधीते तं वसन्तम् अधीते इति वासन्तिकः इति भवितुमर्हति। एवमेव कैयटो भवति यत्र वसन्तः वर्ण्यते यथा ऋतुसंहारे वसन्तस्य वर्णनं वर्तते। यदवा वसन्ते अधीयते, यह ग्रन्थः केवलं वसन्ते अधीयते एवं कश्चन ग्रन्थः स्यात् चेत् तर्हि सः वसन्तः इत्युच्यते। तमधीते इति वासन्तिकः। तो यद्वा वसन्ते अधीयते ताच्छब्दं लभते एवं रूपेण कैयटोपि एतस्य विषये व्याख्यानं कृतवान्। अग्रे तावत् सूत्रं वर्तते प्रोक्ताल्लुक। प्रोक्ताल्लुक इति सूत्रविषये अत्र काशिकाकारः वदति प्रोक्त सहचरितः प्रत्ययः प्रोक्तः। प्रोक्त सहचरितः प्रत्ययः अपि प्रोक्तः कथ्यते। अर्थात् तेन प्रोक्तम् इति सूत्रेण विहितः यः प्रत्ययः सः प्रत्ययः प्रोक्त शब्देन गृह्यते। तस्य प्रोक्तार्थे विहितस्य विहितार्थः यः प्रत्ययः सः प्रोक्त प्रत्ययान्त शब्दः वर्तते। तस्मात् अधेत्रि वेदित्रि इत्युभयोः उत्पन्नस्य प्रत्ययस्य लुक् भवति। यथा पाणिनिना प्रोक्तं पाणिनीयम्। तो पाणिनिना प्रोक्तं पाणिनीयम् अत्र वृद्धाच्छ इति सूत्रेण छ प्रत्ययः भवति। तेन पाणिनि इति शब्दः वर्तते। अत्र क्षम्यताम्, पाणिनिना प्रोक्तं पाणिनीयम् इति प्रोक्तात् अत्र छ प्रत्ययः भवति। तर्हि तस्य पाणिनीयं भवति। तदधीते इति विग्रहे पाणिनि अर्थात् पाणिनीयम् अधीते इति पाणिनीयः। एवं आपिशलम् अपिशलिना प्रोक्तम् आपिशलम् अधीते इति आपिशलः। अत्र प्रोक्ताल्लुक् भवति। अर्थात् प्रोक्त प्रत्ययान्ताद् उभयोः उत्पन्नस्य लुक् भवति। अत्र प्रत्ययस्य लुक् भवति। अत्र पाणिनिना प्रोक्तं पाणिनीयम् अधीते इति विग्रहे तदधीते तद्वेदवादि सूत्रेण यः अण् प्रत्ययः पाणिनीय शब्दात् विहितः तस्य अत्र लुक् भवति। तेन पाणिनीयः इत्येव भवति। एवमपि आपिशलम् इत्यत्र अपि तथैव वर्तते। आपिशलिना प्रोक्तम् इति आपिशलम् अधीते वेद इति विग्रहे अत्र यः विहितः पुनः अण्यन्तात् अण् प्रत्ययः तस्य प्रोक्ताल्लुक् सूत्रेण लुक् भवति। अत्र दोषः कः, लाभः कः उच्यते। अत्र स्त्रियां स्वरे च विशेषः। अर्थात् अण् प्रत्ययान्तत्वात् तत्र ङि प्रत्ययः भवति। अण् प्रत्ययान्तस्य न भवति तर्हि तत्र टाप् भवति। स्त्रियां स्वरे च विशेषः। अत्र स्त्री विषये अत्र किं भवति? अत्र पाणिनीय शब्दः अत्र पाणिनिना प्रोक्तं पाणिनीयम् इति वृद्धाच्छ अत्र छ प्रत्यये कृते सति पाणिनीय इति शब्दः भवति। अत्र अण् प्रत्ययस्य लोपे स्त्रीत्वविवक्षाम् अत्र टापिसेति पाणिनीय इति भवति। किन्तु यथा ब्राह्मण इति शब्दः तत्र क्षम्यताम् तत्र पाणिनीया ब्राह्मणी इति भवति। अन्यथा अण् प्रत्ययः तस्य लुक् न स्यात् तर्हि अण्त्वा तत्र ङीपि सति पाणिनीयी ब्राह्मणी इति रूपं स्यात् इत्येव अत्र विचारः काशिकाकारेण कृतः वर्तते। अत्र विषये भाष्यकारः वदति अयुक्तोऽयं निर्देशः प्रोक्तादिति भवितव्यं सौत्रः निर्देशः। अर्थात् प्रोक्तात् इति कथनम् उचितं नास्ति। प्रोक्तात् प्रोक्ते भवः प्रोक्तः प्रत्ययः एवं प्रोक्ताल्लुक् इति वक्तव्यम्। अत्र प्रोक्ताल्लुक् इति कथम् एतत् सूत्रं वर्तते?
तदा अत्र भाष्यकारः समाधाय सौत्रः निर्देशः प्रोक्त शब्द से यह स्वरितत्वं प्रतिज्ञातं तेन तधिकार विहित प्रत्यक्ष ग्रहण भवति। स्वरितत्व प्रतिज्ञा वाला स्वरितेन अधिकः गम्यते, अतः अत्र प्रोक्त शब्द ने प्रोक्तार्थे प्रत्यक्ष ग्रहण भवति इति रूपेण कय्यटः समादधाति। अग्रे तावत् सूत्रं वर्तते सूत्राच्च कोपधात्। सूत्राच्च कोपधात् इति विषये अत्र काशिकाकारः वदति अत्र सूत्रवाचिनः ककारोपधात् उत्पन्नस्य प्रत्ययस्य लुग् भवति। अत्र सूत्रवाची यः शब्दः भवेत् ककारोपधश्च स्यात्, तस्मात् उत्पन्नस्य प्रत्ययस्य लुक् भवति। अत्र अप्रोक्तार्थम् अयम् आरम्भः वर्तते। यथा पाणिनीयम् अष्टकं सूत्रम्, अत्र अष्टकम् अधीते वेत्ति वा इति विग्रहे अत्र यः अष्टक शब्दात् अण् प्रत्ययः भवति तस्य सूत्रात् कोपधात् सूत्रेण अष्टक शब्दात् विहितः अयण् अण् प्रत्ययः तस्य लुक् भवति, तेन अष्टकाः पाणिनीयः इत्येव रूपं वर्तते। एवं वैयाघ्रपाद तत्र ग्रन्थः यः वर्तते तत्र 10 प्रकरणानि सन्ति, अतः तः 10 सन्ति। अस्मिन् असौ दशकः, अत्र ठन् प्रत्ययः वर्तते, तदेव तत्र दशक शब्दः भवति। दशकम् अधीते वेत्ति वा इति दशकाः अत्रापि विहितः यः अण् प्रत्ययः तस्य सूत्राच्च कोपधात् सूत्रेण लुग् भवति। संख्या प्रकृतेरिति वक्तव्यम्। अत्र संख्या इति प्रकृति इत्यस्य शब्दग्रहणं भवति। इह महावार्तिकं सूत्रं विद्यते, महावार्तिकः अत्र लुक् न भवति। कालापकम् अधीते कालापकः अत्र न भवति। अत्र संख्या प्रकृतेः ग्रहणं भवति, संख्या या प्रकृति तस्य ग्रहणं भवति। एवं रूपेण यथा अष्टका त्रिकाः काशकृत्स्नाः, दशकाः वैयाघ्रपादीयाः, अष्टकाः पाणिनीयाः, तो अत्र संख्यारूपा प्रकृति गृह्यते। यत्र संख्यारूपा प्रकृति नास्ति तत्र लोक न भवति। यथा महावार्तिकं सूत्रम् अधीते महावार्तिकः अत्र लुक् नास्ति, एवं कालापकम् अधीते कालापकः अत्र यतो यत्र संख्या प्रकृतिस्वरूपं नास्ति। कोपधात् इति किं? चतुष्टयम् अधीते चातुष्टयः, अत्र ककारोपधगत्वं नास्ति, अतः अत्रापि न प्रवर्तते। एवं रूपेण एतस्य सूत्रस्य व्याख्यानं काशिकाकारेण विहितम्। अत्र सूत्राच्च कोपधात् सूत्रविषये केवलम् एकमेव वाक्यम् अत्र वर्तते व्याख्यानाय, संख्या प्रकृतेः इति वक्तव्यम्। अत्र संख्या प्रकृतिक शब्दः स्यात्, यथा अष्टक दशक त्रिक एवं रूपेण तद्भिन्नः कश्चन शब्दः तत्र न भवति। यथा महावार्तिकः चान्दनगन्धिकः कालापकः अत्र न भवति, तेन अत्र नास्ति। यथा 8 अध्यायाः परिवाणम् अस्य इति ग्रन्थ इति विग्रहे संख्या अतिशदन्तायाः कन् इति कन् प्रत्यये कृते अष्टक इति शब्दः भवति, तर्हि अष्टकम् अधीयते वेत्ति वा इति विग्रहे अत्र अष्टक शब्दात् विहितः प्रत्ययः तस्य सूत्राच्च कोपधात् सूत्रेण लोके सति एवं रूपेण शब्दः निष्पद्यते। अग्रे तावत् सूत्रं वर्तते छन्दो ब्राह्मणानि च तद्विषयाणि। छन्दो ब्राह्मणानि च तद्विषयाणि इति सूत्रविषये तावत् काशिकाकारः वदति अत्रापि प्रोक्तग्रहणस्य अनुवर्तनं भवति। तो छन्दांसि ब्राह्मणानि च प्रोक्तप्रत्ययान्तानि तद्विषयाणि अण् एव भवन्ति। अर्थात छन्दांसि ब्राह्मणानि च प्रोक्तप्रत्ययान्तानि, अर्थात एवं भूतः प्रोक्तप्रत्ययान्तः यः शब्दः यः छन्दो विषयकः ब्राह्मण ग्रंथ विषयकश्च वर्तते, तद्विषयाणि एव भवन्ति। तद्विषयाणि तद्विषय स्वरूपाणि एव भवन्ति। अधेत्रि वेदित प्रत्यय विषयाणि ते अध्येत्रि वेदित्रि प्रत्यय विषयाणि, अर्थात तदधि तद्वेद इति सूत्रेण विहिता यः अण् प्रत्ययः तद्विषयकानि एतानि भवन्ति। छन्दांसि ब्राह्मणानि, अर्थात छन्द विषयक वाक्यानि ब्राह्मण विषयक वाक्यानि पदानि वा।
अत्र विषयार्थः इत्यस्य किं तात्पर्यं भवति? एतस्मिन् विषये उच्यते अनन्यभावः विषयार्थः। अनन्यभावः नाम यस्य कश्चन अन्यः अभिप्रायः न भवति स एव विषयार्थः उच्यते। तेन स्वातन्त्र्यम् उपाध्यन्तरयोगो वाक्यं च न निवर्तते। तेन स्वातन्त्र्यम् उपाध्यन्तरयोगः वाक्यं। तो स्वातन्त्र्यम् अर्थात् भिन्न रूपेण विहितः उपाध्यन्तरयोगः यस्य तत्र अन्यः उपाध्या तत्र सम्बन्धः वर्तते एवं भूतं यद् वाक्यं वर्तते तन्न निवर्तते तस्य विषये तत्र एतस्य प्रयोगः न भवति। यथा कठेन प्रोक्तम् अधीयते अत्र कठ शब्दः अत्र छन्दोवाची वर्तते। तेन कठाः एवं तत्र कठाः इति भवति, एवं मौदाः इति भवति, एवं पैप्पलादाः आर्चाभिनिकः वाजसेयिनः एते शब्दाः अत्र निष्पद्यन्ते। एतेभ्यः सर्वेभ्यः विहितः यः प्रत्ययः वर्तते तस्य विषये एते सर्वे मन्त्रवाचकाः शब्दाः सन्ति। पैप्पलादाः आर्चाभिनः वाजसेयिनः एते सर्वे शब्दाः अत्र छन्दोवाचिनः वर्तन्ते। एवं ब्राह्मणवाचिनः शब्दाः ताण्डिनः, भाल्लविनः, शाट्यायिनः, ऐतरेयिनः एते सर्वे शब्दाः तथैव भूताः सन्ति। एवं एतेभ्यः शब्देभ्यः तो अत्र छन्दोप्राणि तद्विषयाणि प्रोक्त विषय प्रोक्तत्वेन एतेषाम् अत्र ग्रहणं भवति, तेषां लुकादिककार्यं न भवति इत्यर्थः। ब्राह्मण ग्रहणं किं यावतः छन्द एव तत् अर्थात् मंत्रभागत्वेन यः वर्तते तस्य एव ग्रहणं स्यात्। ब्राह्मणानां ग्रहणं एतदर्थम् अत्र ब्राह्मण ग्रहणम् अकृतं। यतोहि अत्र छंद इति पदेन केवलं तत्र मंत्राणामेव ग्रहणं स्यात्। ब्राह्मण विशेष प्रतिपत्त्यर्थम् अत्र वर्तते ब्राह्मण शब्दः। इह तद्विषया मा भूत् याज्ञवल्क्येन प्रोक्तानि ब्राह्मणानि याज्ञवल्क्यानि तत्र न भवेत् एतदर्थमेव अत्र तथा उक्तं वर्तते सौलभानि। अत्र चकारः यः वर्तते सूत्रे तत्र छन्दो ब्राह्मणानि च तद्विषयाणि अत्र च इति शब्दः वर्तते। तो चकारः किमर्थः? तदा उच्यते चकारः अनुक्त समुच्चयार्थः। यस्य कथनं नास्ति तस्यापि समुच्चयः स्यात् एतदर्थं वर्तते। अत्र तेन कस्य ग्रहणं भवति? कल्पस्य ग्रहणं भवति, सूत्रग्रन्थस्य ग्रहणं भवति। यथा कल्पविषये कश्यपेन प्रोक्तः कल्पः कश्यपेन प्रोक्तं कल्पम अधीते इति काश्यपेनः। एवं कौशिकेन प्रोक्तं कल्पम अधीते कौशकिनः। सूत्र विषये पराशरेण प्रोक्तं तत्र सूत्रम अधीते इति पाराशरिणः। एवमेव शैलानिनः, कर्मन्दिनः, कृशास्विनः एते शब्दाः अत्र साधिताः सन्ति। छन्दो ब्राह्मणीनीतिकं कथं वर्तते? पाणिनीयं व्याकरणं पैङ्गः कल्पः अत्र तु न भवति, यतोहि छन्दो विषयत्वं ब्राह्मण विषयत्वम् अत्र नास्ति। एवं रूपेण एतत् सूत्रस्य व्याख्यानम् अत्र कृतं वर्तते काशिका ग्रन्थे। अधुना भाष्ये तद्विषये कः विचारः तावत् उच्यते। भाष्ये तत्र पूर्वम् अयमेव प्रश्नः उपस्थापितः, एतत् सूत्रस्य आवश्यकता एव का वर्तते। अत्र उच्यते किमर्थमिदम् उच्यते इति प्रथमः एव प्रश्नः अत्र समागतः। किमर्थम् उच्यते? अत्र कैयटः किञ्चित् विचारयति। किमर्थमिदम् उच्यते इति प्रश्नस्य विषये एव अत्र भाष्यकारस्य कः आशयः एतद्विषये तद्विषये एव वदति कैयटः। कथयति इह प्रोक्तप्रत्ययान्तस्य अनेकः प्रकारः दृश्यते। कीदृशः अनेकः प्रकारः दृश्यते? तत्र प्रोक्तप्रत्ययान्तस्य प्रथमः प्रकारः दृश्यते स्वातन्त्र्य। तेन रूपेण तस्य तथा प्रयोगः भवति। अनन्तरम् उपाध्यन्तरयोगः, अन्यस्य उपाधेः सम्बन्धः भवति। एवमेव तस्य वाक्यस्वरूपेण स्यापि प्रयोगः भवति। व्याकरणमधीते वेद एवं रूपेण छन्दो अधीते वेद एवं रूपेण वाक्यस्य प्रयोगः भवति। एवं अध्येतृवेदित्रोः प्रत्ययश्च अध्येतृ इत्यर्थे भवति, तदधीते इत्यर्थे प्रत्ययः।
तद्वेद इति विषय प्रत्यय तेव रूपेण अनेकः प्रकारः दृश्यते प्रोक्त प्रत्ययान्तस्य यथा अत्र तेषां समेषां तथा प्रयोगोऽपि दर्शितः कैयटेन स्वातन्त्र्यता यथा पाणिनिना प्रोक्तं व्याकरणं पाणिनीयम् उपाध्यान्तरयोगः यथा महत्पाणिनीयम् अत्र महता पाणिनिना प्रोक्तम् इति महत्पाणिनीयम् इत्यभवति वाक्यमदि पाणिनीयम् अधीते इत्यपि वाक्यं भवति अधेत्रिवेदित्रोः प्रत्ययः पाणिनीयाः पाणिनीयं शास्त्रम् अधीते इति पाणिनीयः पाणिनीयं शास्त्रं वेत्ति इति पाणिनीयः इत्यभवति छन्दो ब्राह्मणवाचिनां तु प्रोक्त प्रत्ययान्तानाम् अधेति वेत्ति प्रत्यय विषयतैव इष्यते केवलम् अधेत्रि वेदित्रि विषयिता भवति अन्य विषयता न भवति न तु स्वातन्त्र्यम् अस्ति कथं स्वातन्त्र्यं न स्वतन्त्रतया तस्य प्रयोगः कर्तुं न शक्यते वेदे कथितानि तानि वाक्यानि तत्र निश्चितानि सन्ति तत्र कश्चन अपि तत्र स्वातन्त्र्यं न कर्तुं शक्यते तस्मात् हेतुः तत्र स्वातन्त्र्यं नास्ति उपाध्यन्तरयोगः अपि न कर्तुं शक्यते तानि वाक्यानि एव तत्र निर्वीयन्ते तत्र प्रयुक्तन्ते स्वतंत्रता तस्य तादृशरूपेण वाक्यस्य प्रयोगः अपि न कर्तुं शक्यते अतः अत्र छन्दो विषये ब्राह्मणे विषये प्रोक्तप्रत्ययानाम् अधेति वेति प्रत्यय विषयतैव इष्यते न तु स्वातन्त्र्यं न तु उपाध्यन्तरयोगः न तु वाक्यम् अतः तत्र अनेके प्रकाराः न भवितुमर्हन्ति तद्विषयार्थम् इदं सूत्रं वर्तते क्रियमाणेऽपि चैतस्मिन् अधीते वेद इत्यधिकारात् अध्येत्रिवेदेत्रि विषयस्य वाक्यस्यैव निवृत्तिः भवति तथैव सिद्ध्यते न तु तत्र स्वातन्त्र्य आदेः स्वरूपं तिष्ठति इति मत्वा किमर्थम् इति प्रश्नः इति कैयटः सम्यक्तया तत्र भाष्यास्यम् अत्र किमर्थमिति उच्यते इत्यस्य अत्र प्रकटितवान् अग्रे तावत् एतस्मिन् विषये वार्तिककारः कात्यायनः कथयति अन्यत्राभिधेयस्य नित्यत्वात् छन्दो ब्राह्मणानां तद्विषयवचनम् अर्थात् अन्यत्र अभिधेयम् अनित्यं भवति अभिधेयम् अनित्यं भवति इत्युक्ते तत्र एवं भवति तत्र यः अर्थः अत्र वाच्यत्वेन गृहीतः भवति तेन रूपेण तदबोधनाय प्राप्तानि यानि पदानि तेषां बोधन विषये यः शब्दस्य प्रयोगः भवति तत्र स्वातन्त्र्यं भवति पाणिनीयम् इत्यपि प्रयुक्तुं शक्यते पाणिनीयः इत्यपि प्रयोगं प्रयुक्तुं शक्यते भाष्यकारात् वदति पाणिनीयम् इति वा भवति पाणिनीया इति वा भवति पाणिनिना प्रोक्तं पाणिनीयं शास्त्रं पाणिनीयम् अधीते इति पाणिनीयाः इति उभयोः प्रयोगः भवति स्वातन्त्र्यं वर्तते अन्यत्र अभिधेयस्य अनित्यत्वात् छन्दो ब्राह्मणानामपि अनित्यता स्यात् चेत् कश्चन निर्देशः न स्यात् तत्रापि स्वेच्छा स्यात् प्रयोक्तॄणां सा स्वेच्छता न भवेत् इष्यते तद्विषयतैव स्यात् अर्थात अत्र छन्दो ब्राह्मणानां तद्विषयतैव स्यात् तत्र अनित्यत्वं न स्यात् किन्तु तन्नित्यत्वं तद्विषयत्वं कथं भवितुमर्हति विना वाक्यम् अतएव अत्र भाष्यकारः तच्चान्तरेण यत्नं न सिद्ध्यति इति छन्दो ब्राह्मणानां तद्विषयवचनम् इति सूत्रं पृथक्तया अत्र भगवता पाणिनिना कृतम् एवमर्थम् इदं सूत्रम् उच्यते एवं रूपेण भाष्यकारः पुनः पृच्छति तर्हि भवान् यत् प्रयोजनम् एतत् सूत्रस्य कथितवान् तत् प्रयोजनं वस्तुतः अस्ति वा न वा अत्र तद् वाक्यं दृढयितुम् अयं प्रश्नः सञ्जातः भाष्यकारः कथयति किं तर्हि अर्थात् अवश्यमेव तत् प्रयोजनमस्ति यत् प्रयोजनम् अस्माभिः साम्प्रतं कथितं वर्तते अत्र वार्तिकं भवति तत्र यथाधिकारं तद्विषयप्रसङ्गः तत्र यथाधिकारं तद्विषयता प्राप्नोति कथं तत्र यथाधिकारं तद्विषयता प्राप्नोति उच्यते अधीते वेद इति वर्तते तेन अधेत्रिवेदित्रो तद्विषयता स्यात् ये अन्ये उपचाराः तत्र न स्यात् यदा एवम् उच्यते तर्हि अधेत्रिवेदित्रयोः यः विषयता अत्र स्यात्
ये अन्ये उपचाराः वर्तन्ते यथा पूर्वम् उक्तमासीत् तत्र स्वातन्त्र्यं वर्तते उपाध्यन्तरयोगः भवति वाक्यं भवति तद्विषयता अत्र न भवितुमर्हेत्। अत्र उच्यते यथेह भवति यदा कुत्र एवं भवति अन्य उपचारः पाणिनीयं महत्सुविहितम् अत्र उपाध्यन्तरयोगरूपेण कथनं वर्तते एवं विहापि स्यात् कथं महत्सुविहितम् अत्रापि अत्र उपाध्यन्तरयोगः स्वातन्त्र्यमत्र वर्तते एवं रूपेण अत्र तथा न भवितुमर्हेत्। अत्र कैयटः तत्र यथाधिकारम् इति विषये कथयति अधिकारम् अनितिक्रम इत्यर्थः अधीते वेदित्यधिकारात् वेदित्री अध्येत्री वेदित्रोरेव विवक्षितयोः तद्विषयता विधीयमान तद्विषयमेव वाक्यं निवर्तयेत न तु क्रियान्तर विषयम् एवं रूपेण अत्र प्रतिपादितम्। अग्रे तावत् वार्तिकं भवति सिद्धं तु प्रोक्ताधिकारे तद्विषयवचनम्। अत्र वार्तिककारः कथयति सिद्धं तु प्रोक्ताधिकारे तद्विषयवचनात् सिद्धमेतत् कथं सिद्धमेतत् प्रोक्ताधिकारे एव तद्विषयता वक्तव्यः अन्यत्र नहीं। प्रोक्ताधिकारो नाम तेन प्रोक्तम् इत्यस्य अधिकारे तो प्रोक्ताधिक तद्विषयता अर्थात छंदो ब्राह्मणानि अध्येत्रिवेदित्रयोः विषये अत्र भवन्ति अन्यत्र न भवन्ति अर्थात अत्र प्रोक्ताधिकारे एव तत्र अध्येतृ विषयता वेदितृ विषयता अत्र भवति अन्यस्य विषयता न भवति। अत्र प्रश्नः भवति यद् भवान् इत्थं कथयति तर्हि तदर्थं तत्र अध्येतृ वेदितृ इति पदयोः ग्रहणं करणीयं स्यात् तत्तर्हि अध्येतृ वेदितृ ग्रहणं कर्तव्यम् ननु च इहापि क्रियते यदा अत्र इहापि क्रियते अर्थात छंदो ब्राह्मणानि इति सूत्रे तद्विषयाणि यथा उक्तं तथैव अध्येतृ वेदित्रर्थ बोधकम् एवं रूपेण अत्र करणीयं स्यात्। उच्यते परार्थमेतद् भवति तदधीते तद्वेदो परार्थमेतद् वर्तते। एवं तर्हि यावत् इह छंदो ब्राह्मण ग्रहणं तावत् तत्र अध्येतृ वेदित्र ग्रहणं यथा छंदो ब्राह्मण ग्रहणं वर्तते तथैव अत्र अध्येतृ वेदित्र ग्रहणमपि स्यात्। उच्यते ननु च तत्रापि क्रियते अर्थात तत्रापि तस्य ग्रहणं क्रियते परार्थं तदिति इत्यस्य तात्पर्यं वर्तते परार्थं तद्भविष्यति अर्थात छंदो ब्राह्मण्यान् अध्येतृ वेदित्रोः एवं रूपेण अत्र स्यात्। तत्र भाष्यकारः परार्थं तद्भविष्यति इति विषये कथयति पुराण प्रोक्तेषु ब्राह्मण कल्पेषु इति सूत्रम् अग्रे तावत् सूत्रं वर्तते शौनकादिभ्यश्छन्दसि इति। अत्र उभयत्र इह वा छंदो ब्राह्मण ग्रहणं क्रियते तत्र वा अध्येतृ वेदितृ ग्रहणं करणीयं स्यात्। उच्यते कोऽन्वत्र विशेषः अत्र विशेषः कः भवति तत्र उच्यते याज्ञवल्क्यादिभ्यः प्रतिषेधः अर्थात यत्र साक्षात् छन्दसः ग्रहणं वर्तते ब्राह्मण ग्रहणं भवति तत्रैव एतत् कार्यं वर्तते यत्र याज्ञवल्क्य प्रभृति ऋषीणां तत्र प्रयोगः भवति तत्र प्रतिषेधः स्यात् तत्र एतत् कार्यं न भवेत् एतदर्थम् एतस्य कथनं वर्तते याज्ञवल्क्यादिभ्यः प्रतिषेधः वक्तव्यः याज्ञवल्क्येन प्रोक्तानि ब्राह्मणानि याज्ञवल्क्येन प्रोक्तानि सुलभानि एवं विषये अत्र ब्राह्मणानि सौलभानि अत्र प्रयोगः तादृशः न स्यात् एतदर्थम् अत्र कृतं वर्तते। किं प्रोक्ताधिकारे तद्विषयता क्रियते इत्यतः याज्ञवल्क्यादिभ्यः प्रतिषेधः वक्तव्यः अर्थात तत्र प्रतिषेधः स्यात्। उच्यते नेत्याः सर्वथा याज्ञवल्क्यादिभ्यः प्रतिषेधः वक्तव्यः
अर्थात सर्वथा याज्ञवल्क्यादीनां प्रतिषेधः वक्तव्यः अन्यवा न वक्तव्यः। एतद्विषये कैयटः कथयति याज्ञवल्क्यस्य अपत्यम् इत्यत्र यज्ञवल्क्यस्य अपत्यम् इत्यत्र गर्गादिभ्यो एति सूत्रेण तत्र यज्ञवल्क्य शब्दात् य प्रत्ययग्रथे याज्ञवल्क्यो इति रूपं भवति। तदन्तात् प्रोक्तार्थे अत्र कण्वादिभ्यो गोत्रे इति सूत्रे अत्र अण प्रत्ययः वर्तते, तद् विषयता अत्र न भविष्यति। अतः सर्वथा याज्ञवल्क्यानां प्रतिषेधो वक्तव्यः इत्यस्य कथनस्य आशयः। अत्र सौलभेन प्रोक्तम् अधीते तेन प्रोक्ते अण प्रत्ययः, एतस्य विषये अत्र सौलभान् इत्यपि वर्तते। इत्थम् अत्र प्रोक्ताधिकार विषये अत्र विचारः जातः। अग्रे तावत् अत्रैव वार्तिकं वर्तते इनिर्वा प्रोक्ते तद्विषयः अथवा इनिः प्रोक्ते तद्विषयः भवति इति, अर्थात इन प्रत्ययः प्रोक्त विषय भवति। अत्रापि विचारः भवति, अर्थात इन शब्देन अत्र णिनि अपि गृह्यते। तेन करबन्धकर्षश्वादिनिः इति इनि प्रत्ययः एवं णिनि प्रत्ययः अपि तद्भवति। एवं रूपेण एतस्य विषये विचारः जातः। अत्र पुनः आक्षेपः भवति यदि इनिः प्रोक्ते तद् विषयः भवति इत्युच्यते एवमपि पैङ्गी कल्पः अत्रापि प्राप्नोति पिङ्गेन प्रोक्तः अत्र कल्प इति सूत्रेण अत्र णिनि प्रत्ययः तस्यापि ग्रहणं स्यात्। एतद्विषये उच्यते काश्यप कौशिक ग्रहणं च कल्पे नियमार्थम्। अत्र काश्यप कौशिक शब्दस्य ग्रहणं कल्प विषये कृतं वर्तते, तत्र नियमार्थम् एतद् ग्रहणं भविष्यति। कथम्? अत्र काश्यप कौशिकाभ्याम् एव इनिः कल्पे तद् विषयः भवति, न अन्येभ्यः भवति। अर्थात् काश्यप शब्दात् कौशिक शब्दात् इन प्रत्ययः भवति, अन्येभ्यः अत्र न भवति इत्यर्थः। एवमपि क्षणादीनां तद्विषयता न प्राप्नोति। तैत्तिरीयाः वारतन्तवीयाः अत्र क्षण प्रत्ययः भवति, तस्यापि विषयता न प्राप्नोति। अत्रापि उच्यते यदि पुनः क्षणादयः प्रोक्ते तद्विषयाः भवन्ति, अर्थात् चेत् क्षणादयः प्रोक्ते तद्विषयाः भवन्ति तर्हि उच्येत। एवमपि पैङ्गीकल्पः अत्रापि प्राप्नोति, सोऽपि तत्र प्रोक्तविषयः भवति। तदा उच्यते काश्यप कौशिक ग्रहणं च कल्पे नियमार्थमिति, अर्थात् कल्प विषये तादृशः प्रयोगः न भवति इत्यर्थः। एवमपि औत्सारिकाणां तद्विषये न प्राप्नोति, यथा क्रौण्डाः काङ्कताः मौदाः पैपलादाः। एतद्विषये किं करणीयं? तदा भाष्यकारः एतद्विषये समादधाति क्षणादयश्चापि औत्सर्गिकान् अध्येतृवेदितो वेदित्र्युरेव बाधेरन्। अर्थात् क्षणादयः ये प्रत्ययाः वर्तन्ते ते औत्सर्गिकाः, ये तत्र प्रत्ययाः सन्ति औत्सर्गिकान् अध्येतृवेदित्रेव बाधेरन्। अध्येतृवेदित्र विषये ये औत्सर्गिकाः शब्दाः सन्ति तेषां विषये तत्र क्षणादयः बाधेरन्। ये अन्ये उपचाराः तत्र न बाधेरन्, इसलिए अतः तैत्तिरेण प्रोक्ताः श्लोकाः एतत् रूपेण वाक्यं भवितुमर्हति। अग्रे तावत् समाधान विषये उपसंहारत्वेन भाष्यकारः कथयति अस्तु तर्हि अविशेष, अर्थात् सामान्येन वयं कथयामः। उच्यते सामान्येन कथयिष्यन्ति तर्हि याज्ञवल्क्यादिभ्यः प्रतिषेधः इति कथनस्य का गतिः स्यात्, ननु चोक्तं याज्ञवल्क्यादिभ्यः प्रतिषेधः इति। तदा भाष्यकारः कथयति वक्ष्यते तत् याज्ञवल्क्यादिभ्यः प्रतिषेधः तुल्यकालत्वादिति। तुल्यकालत्वात् याज्ञवल्क्यादिभ्यः प्रतिषेधः तत्रैव वक्तव्यं, तद्विषयता च न भवति। पुनः प्रश्नः भवति कथं काश्यपिनः कौशिकिनः, अर्थात् काश्यप शब्दात् कौशिक शब्दात् तत्र इनिः प्रत्ययः साधितः, तस्य विषयता कथं स्यात्? अत्र एते शब्दाः कौशिकिनः काश्यपिनः कथं सिद्धाः स्युः? उच्यते इनिः प्रोक्ते तद्विषयः भवति इत्युच्यमाने अवश्यम् अत्र काश्यप कौशिक ग्रहणं कल्पे नियमार्थम् अत्र द्रष्टव्यर्थात् तत्र करणीयमित्यर्थः। तदेव इदानीं विध्यर्थं भविष्यति। तत्र पुनः प्रश्नः भवति पराशरिणः शैलानिनः एते कथं सिद्ध्यन्ति? तदा उच्यते अत्रापि तद्विषयता च इत्यनुवर्तिष्यते। यतोहि सूत्रं यद् भवति अत्र छन्दो ब्राह्मणानि च तद्विषयाणि,
तो च इति कथनस्य सत्वात् अत्र पराशर शब्दात् शैलाल शब्दादपि अत्र णिः प्रत्ययः भवति तेन पाराशरिणो भिक्षवः शैलारिणो नटाः एतेपि तत्र सिद्ध्यन्ति। एवं रूपेण भगवता भाष्यकारेण अत्र भूयान् विचारः कृतः वर्तते। अत्रैव विरम्यते। सर्वेभ्यो नमः। जयतु संस्कृतं, जयतु भारतम्।